ஓம் ஸ்ரீ மகாணாதிபத்தை நம ஓம் ஸ்ரீ குரு நமஹிரமணியுங்க சதா திரிஹந்திரி மகாத்திவக் பஞ்சாஸ் மாநில विधत्तां श्रियङ्कापि कल्याणमूर्तिः न जानामि सप्तं न जानामि चातम् न जानामि पद्यं जाना न जानामि गद्यम् चिरेका शरास्याहु विद्यापदे मे मुखान् गिरश्चापि चित्रम् मयूरादिरूढं महावाक्यगूढम् मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महामेवभावम् महादेवबालं भजे लोकपालम् यदा संनिधानं गतामानवामि भव स्ते तदैव इति यञ्जयं सिन्धुतीय आस्ते तमीरे पवित्रम् पराशक्तिपुत्रम् यथा ते स्तरङ्गालयं यान्ति गङ्गा स्तैवापदः सन्निधौ मे तीवो विपङ्क्तेरुणाम् दर्शयन्तम् सदा भावये हृत्सरोजे गुहन्तम् गिरौ मन्निवासे नरायेधिरूढा सदा पर्वते राजचेतेधिरूढा इतीव ब्रुवम् गन्धसैनाधिरूढः सदेवो मुदेने सदा मकोऽस्तु महाभ्योदितीरे महापापचोरे मुनीन्द्रानुकूले सुबन्धाक्यसैले गुहायां वसन्तं स्वभावालसन्तम् जनार्तिं हरन्तं श्रयाणो गुहम् न सत्स्वर्ण गेहे वृणाम् कामदोहे सुमस्तोमसञ्छन्दमानिक्यमञ्ची समुद्य सदा भावये कार्तिकेयं सुरेशम् सखे मञ्जुलेत्यन्तसूणि मनोहारि लावण्यपीयूषपूर्णि मनःषट्पदो मे भव क्ले स तप्तः सदा मोदतां स्कन्दते पावपत्नी सुवर्णा भदीयाम्बरैर्भासमाना കൊണത്കി മേഖലാ ശോഭമാന ലസത്തിട്ടേന വിദ്യോതമാന കടിംഭാവ സ്കന്ദീസോ സ്ഥാനിംഗന സപ്താശ്മീരരാഗം नमस्याम्यहं तारकारे तमोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लिप्तदण्डान् स्वनीलादृताण्डान् हतीन्द्रारिषण्डान् जगत्प्राणसण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदाः शन्दृगाङ्कायणि स्युः समुद्यन्त एव स्थिताञ्चेत् समन्तात् सदा पूर्णबिम्बाः कलङ्कैश्च हीनान् सदा त्वन्मुखानाम् ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः कटाक्षावली चञ्च कटाक्षावलीभृङ्गम्भोज्ज्वलानि सुधास्यन्दिबिम्बाधराणि सुसूना तवालोक एषन्मुकाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वचस्य दयास्य दिषु वादसस्वीक्षणेषु मयिषः कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेसि जीवेति श्रद्धा जपन्मन्त्रणी सोमुदा जिघतेयाम् जगद्भारभृव्यो जलन्नाततेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामश्चलकुण्डलश्रीलसद्गण्डभागः कटौ पीतवासाः कर्यचारु सतिः पुरस्तान्नमास्तान् पुरायेस्तनूजः इहा याहि वत्सेति हस्तान् प्रसार्या हयत्यादराङ्करे मातुरङ्कात् समुत्पत्यता तं स्वयं तम् कुमारम् हरा भजे बालमूर्तिम् कुमारे सूनो गुहस्कन्दसेनापते शक्तिपादे मयूराधिरूढा पुलिन्दात्म चाकान्तभक्ताहारिन् प्रभोतारकारे सदा रक्ष मां त्वम् प्रशान्तीन्द्रिये नष्टसन्न्ये विचेष्टे। कपोद्गारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीम् द्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चन्देषु कोपात् बिन्दीति तर्जयत्सु मयूरम् समारुह्य माभैरि त्वम् पुरः शक्तिपाने ममायाहि शीघ्रम् प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृताब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राणोक्ता त्वया सूरनामा हतस्तारकः सिंहवक्त्रश्च दैत्यः ममान्तर्हृदिस्तं मनः क्लेशमेकम् नहं सिप्रभो करोमि क्वयामि हम् सर्वदा दुःखभारावसन्मो भवान् धन्यं न याचे भवद्भक्तिरोधम् सदा क्लृप्तबाधम् ममादि घृतम् नासयोमासुतत्त्वम् अपस्मारकुष्टक्षया सह प्रनेह ज्वरोन्मादगुल्मादिरोगामहान्तः पिसा चाश्च सर्वे भवत्पत्रभूतिम् विलोक्यक्षमात्तारकारे द्रवन्ते दृसिस्कन्दमूर्तिस्रुतौ श्रुतौ स्कंद मुखे मे पवित्रं सदा तच्चरित्रम् तस्य कृत्यम् वपुस्तस्य धृत्यम् गुहे सन्तुलीनामनाशेषभावाः नृणीनामुताहो नृणाम् भक्तिभाजामभीष्टप्रदा सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वापदाने गुहादेवमन्यं न जाने न जाने कलत्रं सुता बन्धुवर्गः असु वा नरो वाथनारि गृहे ये मदीयाः यजन्तो न सुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमारा मृगाः पक्षिणोदंसकायो च दुष्टा स्तता व्याधयो बाधकाव्येन भङ्गे भवति तीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चोणितक्रौ च सैना जनिप्रीपिता च स्वपुत्रापराधम् सहेतेन किं देवसेनाधिनाथ अहं चाति बालो भवान् लोकतातः क्षमस्वापराधम् समस्तम् महे स नमः केकिने तुभ्यं नमस्चाव तुभ्यं नमः कुक्कुताय नमः सिन्दरे तुभ्यम् पुनः स्कन्दमूर्ते नमस्ते नमस्तु जयानन्दभूमं जया पारधाम जया मघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जया शेषबन्धो त्वं सदा मक्तिदाने ससूनो भुजङ्गाक्यवृत्तेन कृतं स्तरम्यः फटे भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुर्लभेत् स्कन्दसायुज्यमन्ते नर सः